अथ देवी सूक्तम् ॐ देवीं देवाः तां विश्वरूपाः पशवो वदन्ति सा नो मन्द्रे शमुर्जन् दुहान यद्वाग्वदन्त्यविचेतनानि राष्ट्रीदेवानां राष्ट्री चतस्र ऊर्जन् दु दुहेपयामुंसि क्व स्विदस्याः परमं जगाम अनन्तामन्तादधिनिर्मितां महीम् यस्यां देवा अदधुर्भोजनानि एकाक्षरां एकाक्षरान् द्विपदा षट्पदां च उपजीवन्ति विश्वे वाचं देवा उपजीवन्ति विश्वे वाचं गन्धर्वाः पशवो मनुष्याः वाची मा विश्वा भुवनान्यर्पिता सा नोहवञ्जुषतामिन्द्रपत्नी वागक्षरं प्रथमजाहृतस्य वेदानां माता अमृतस्य नाभिः सानो जुषणोपयज्ञमागात् अवन्ती देवी सुहवामे अस्तु या मंत्रकृतो मन्त्रकृतो मनीषिणः अन्वैच्छन् देवास्तपसाश्रमेण तां देवी उवाच जामहे सा नो दधातु सुकृतस्य लोके चत्वारि वाक्परिमिता पदानि तानि विदुर्ब्राह्मणाय मनीषिणः गुहात्रीणि निहितानि गायन्ति तुरीयं वाचो मनुष्या वदन्ति ॐ शान्ति शान्तिः तिशां